अचिन्त्या व्यक्तरूपाय निर्गुणाय गुणात्मने समस्त जगदाधार मूर्तये ब्रह्मणे नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं कर्वावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुचरण कमलेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो नमः। श्री राम जय राम जय जय राम। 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 अयि भौमित्राणि अस्माभिः पठ्यते सूर्य सिद्धांत नामक ग्रंथः। तर्हि सूर्य सिद्धांत नामक ग्रंथः मयासुर संवादः वर्तते। मयासुर सूर्य ययोः मध्ये यः संवादः अर्थात सूर्यांश पुरुष सूर्ययोः मध्ये यः संवादः वर्तते तस्यैव नाम भवति सूर्य सिद्धान्तः। सूर्य सिद्धान्तस्य आदि में एकादश अधिकाराः अन्तिमे त्रयः अध्यायाः वर्तन्ते। तर्हि द्वितीय मध्यमाधिकारम् अस्माभिः अधीतं। तर्हि अधुना प्रचलति स्पष्टाधिकारः। स्पष्टाधिकारस्य प्रयोजनं वर्तते समेषां ग्रहाणां स्पष्टागति कथं ज्ञायते तद्विषयकं ज्ञानं स्पष्टाधिकारे वर्तते। स्पष्टाधिकारे सर्वादौ यत्र ग्रहाणां या गति अस्माभिः दृश्यते वा या गति पूर्वापरा दक्षिणोत्तरा वर्तते तस्य कारणभूताः शीघ्रोच्च मन्दोच्च पाताख्याः इति उक्त्वा अग्रे गमनं भवति। तदा पूर्वापरा गति निमित्तिकौ शीघ्रोच्च मन्दोच्च स्थाने भवतः। तर्हि एवमेव ग्रहाणां या दक्षिणोत्तरा गति भवति तत्र कारणं वर्तते पातस्थानं। पातस्थानस्य तत्र कारणभूतः पातस्थानं वर्तते। पातवशात् एव ग्रहेषु गति वर्तन्ते। तर्हि पातवशात् एव ग्रहेषु गति वर्तन्ते। तर्हि परन्तु विशेषा स्थितिः तत्र उक्ता। विशेषा स्थितिः नाम बुधशुक्रयोः कृते विशेषदृष्टिः यत्र उक्ता सा दृष्टि वर्तते। बुधशुक्रयोः आधारेण तेषाम् अनयोः ग्रहयोः बुधशुक्रयोः आधारेण एतस्य शीघ्रोच्च आधारेण एव पातस्य कार्यं भवति। पातस्य कार्यं भवति इत्युक्ते पातस्य कार्यं भवति ग्रहाण दक्षिणोत्तरे प्रेषणस्य। ग्रहः दक्षिणोत्तरे भवति। दक्षिणोत्तरे यदा गच्छति ग्रहः तदा तत्र कारणभूताः शीघ्रोच्च नामक स्थानं बुधस्य शीघ्रोच्चं बुधं प्रेषयति दक्षिणोत्तरे। शुक्रस्य शीघ्रोच्चं शुक्रं विक्षेपयति दक्षिणोत्तरे। तर्हि पातस्य कार्यं दक्षिणोत्तरे प्रेषणस्य कार्यस्य दायित्वं पातस्य भवति, परन्तु पातः अत्र कार्यं न करोति। पातस्य अपरनाम भवति चन्द्रस्य पातस्य अपरनाम भवति ईस्ट नोड। इन आङ्ग्लभाषायां वक्तुं शक्यते ईस्ट नोड। ईस्ट नोड नाम क्रांतिवृत्त चन्द्रविमण्डलयोः पूर्वी पश्चिमी सम्पातस्य संज्ञा भवति। ईस्ट नोड एंड वेस्ट नोड इन आङ्ग्लभाषायां टेक्निकल वर्ड वर्तते। तस्य कृते टेक्निकल वर्ड ईस्ट नोड। ईस्ट नोड नाम चन्द्रस्य कक्षा सूर्यस्य कक्षा। सूर्यस्य कक्षा नाम जोडिक चन्द्रविमण्डलयोः पूर्वी संपात नाम ईस्ट नोड राहु, पश्चिमी संपात नाम केतु तस्य संज्ञा वर्तते। एवमेव पातः ग्रहान् दक्षिणोत्तरे विक्षेपयति।
परन्तु बुधशुक्रयोः कृते शिखरोच्च नामक स्थानं पातस्य एव कार्यं करोति, अर्थात् दक्षिणोत्तरे प्रेषयति बुधशुक्रौ। एवमेव अग्रे अपि ग्रहाणां कृते विशेषव्यवस्था उक्ता। तर्हि सूर्यस्य पिण्डं बृहदाकारः वर्तते, लार्जेस्ट् स्केल् वर्तते तस्य स्वरूप बृहदाकारः वर्तते, अतः स्वल्पमेव अपकर्षणं भवति सूर्यग्रहे। तद्वत् तदपेक्षया चन्द्रस्य अल्पतया नाम अल्पः अधिकः भूसापेक्षदृष्ट्या। तर्हि अत्र थियरी ऑफ रिलेटिविटी अत्र ध्यातव्यं। तर्हि ताऊजी यः सिद्धान्तः, ताऊजी यः प्रमाणीकृतः, स एव सिद्धान्तः अत्र अस्माभिः अनुपालनीयं। तर्हि तेनैव एतस्य सापेक्षता सिद्धान्तस्य प्रासंगिकता जाता। तर्हि भू अपेक्षया भूमौ उपविश्य यदि सूर्यं पश्यामः तदा बृहदाकारः तस्य स्थितिः दृश्यते। तर्हि एवमेव चन्द्रस्य स्थितिः स्वल्पमेव दृश्यते, स्वल्पमेव दृश्यमानं भवति चन्द्रः। तर्हि चन्द्रः स्वल्पं दृश्यते, सूर्यः बृहदं दृश्यते। चन्द्रः स्वल्पम् अस्ति, अतः तत्र बहु आकर्षणं तत्र भवति। तयोः कृते वक्रतां कदापि न भवति, यतोहि अनयोः स्थितिः यथा अस्ति, आकाशे अनयोः स्थितिः यथा अस्ति, तत्र कदापि संभावना नास्ति वक्रत्वस्य। सुधीश महोदय वर्तन्ते। सुधीश महोदय, भवद्भिः यद् वीडियो वक्री ग्रहस्य या वीडियो मम संख्यायां मम व्हाट्सएप मध्ये प्रेषितं, तत् पुनः एकवारं प्रेषयतु। तं दृष्ट्वा वक्रत्वं कथं भवति तद् उपस्थाप्य। तर्हि अत्र सूर्यचन्द्रयोः कदापि वक्रत्वं न सम्भवति। वक्रत्वं न सम्भवति नाम तर्हि अन्योः स्थितिः आकाशे तथा अस्ति। तत्र रिपुदमनजी, बहु विलम्बेन भवद्भिः उक्तं, परन्तु अधुना सम्यक्तया दृश्यते। जी, धन्यवादः रिपुदमन, धन्यवादः। रिपुदमन महोदय, एते मनालीतः, यतोहि मनु यत्र आगतः तस्य एव भवति मनाली। एते आचार्य वर्तन्ते। एते भेखली माता याः स्थानं तत्र वर्तते, कुल्लुतः बहु किमपि अन्यथा कृतं तत्र, परन्तु भगवान् शङ्करेण तस्य वधम् अकरोत्। तर्हि यदा जालन्धर सा वृन्दा पूजायां तस्मिन् समये अस्ति, यदा जालन्धर नामकस्य युद्धाय गच्छति। तर्हि तत्र युद्धाय यदा जालन्धर नामक राक्षसः गच्छति, तदा तस्मिन् समये भगवान् विष्णोः जालन्धरस्य स्वरूपं धृत्वा तासां सम्मुखे आगच्छति स्म। तासां नाम वृन्दायाः सम्मुखे आगच्छति स्म। यदा यदा स्वरूपं पश्यति, विष्णोः जालन्धर स्वरूपं धृत्वा यदा वृन्दायाः सम्मुखे आगच्छति, सा पूजां त्यक्त्वा तेषां सम्मुखे आगच्छति। अतः यदा पूजां त्यक्त्वा सा तेषां सम्मुखे यदा आगच्छति, तदैव भगवान् शङ्करः जालन्धर नामक राक्षसस्य स्वशूलेन त्रिशूलेन तस्य वधम् अकरोत् इति अस्माभिः पुराणेषु पठितं। तत्र तद् स्थानं वर्तते बिज्ली महादेव नामक स्थानं। कुल्लुतः 17 किलोमीटर उपरि वर्तते, दक्षिण भागे प्रायः इति मन्ये। तस्य पर्वतस्य दर्शनमपि रिपुदन महोदयाः कक्षायाः पश्चात् कारयन्ति इति अस्माकम् इच्छा वर्तते।
अस्तु तर्हि तत्र अधुना यदा सूर्यचन्द्रयोः वक्रत्वं कदापि न भवति तर्हि सूर्यबिम्बः अधिकं वर्तते स्वरूपम् अधिकं बृहदं वर्तते अतः सूर्यग्रहे किञ्चिदेव आकर्षणं तर्हि तदपेक्षया चन्द्रबिम्बः स्वल्पतया तस्य स्वरूपः भवति अतः तत्र बहवः आकर्षणं भवति बुधशुक्रयोः कृते शिखरोच्च नामक स्थानमेव विक्षेपयति तर्हि अत्र इतोपि भौमादि पंचताराग्रहाणां कृते विशेषा व्यवस्था यतोहि एते अपि अल्पमूर्तित्वात् अल्पमूर्तित्वात् भौमादि पंचताराग्रहेषु शीघ्रमन्दोच्च संज्ञकैः शीघ्रोच्च नामक स्थानं मन्दोच्च नामक स्थानम् एतेषां कृते प्रभावम् उत्पादयति तेनैव एतेषु सप्तग्रहेषु अनेनैव कारणेन वक्रत्वं भवति अस्तु पश्यामः एकवारं कथं सुधीश महोदयेन तस्य कृते बहु समीचीनं वीडियो प्रेषितं तद् अस्माकं कृते निश्चयेन उपकाराय भवति अधुना एव पश्यामः अत्र पश्यन्तु एकवारम् अयि भौमित्राणि ध्यानेन पश्यन्तु अत्र ग्रहस्य वक्रत्वं न भवति परन्तु वक्रत्वं दृश्यमानं अस्ति ग्रहः तु भौमादि पंचतारा ग्रहाः तु स्वस्वकक्षायां भ्रमन्ति स्वकक्षायां ग्रहा भ्रमन्ति एवरी यानी तर्हि भौमादि पंचताराग्रहाः ये वर्तन्ते ते ते सर्वे एव ग्रहाः स्वस्वकक्षायां भ्रम्यमाणाः यथा यथा दृश्यन्ते तत्र कदाचित् कुत्रचित् विशेषा दृष्टिः तत्र लभ्यते तत्र सा दृष्टिः वर्तते वक्रा दृष्टिः वस्तुतः ग्रहः कदापि वक्री न भवति यतोहि यः मार्गः तस्य कृते निर्धारितः तत्र एव ग्रहस्य भ्रमणं भवति परन्तु अस्माकं अस्माकं वेधेन अस्माभिः चक्षुभ्यां यद् दृश्यते तस्य दर्शने ग्रहस्य वक्रत्वम् अनुभूयमानमस्ति वस्तुतः ग्रहाणां वक्रत्वं कदापि न भवति इति एतस्य चलचित्रद्वारा तस्य सम्यक् ज्ञानं भवितुमर्हति अतः मध्ये मध्ये किञ्चित् पोस् कृत्वा अपि किञ्चित् पुनः वक्तव्यम् अतः पश्यन्तु एकवारं स्वस्वकक्षायां ग्रहः कुत्र भ्रमति अत्र ग्रहस्थानं वर्तते अत्र ग्रहस्थानं ग्रहबिम्बम् एषा कक्षा वर्तते एतस्य यदि पुनः एकवारं पश्यन्तु रेक्टोग्रेट् इन आंग्ल भाषायां वक्तुं शक्यते रेक्टोग्रेट् नाम वक्रत्वं दृश्यते वस्तुतः वक्रत्वं न भवति बहुत बार माता पिता ऐसा सोचते हैं बच्चा गलत मार्ग पे चल रहा है क्योंकि सुबह 3 बजे कक्षा अटेंड कर रहा है तो कहीं भटक तो नहीं गया है परंतु वक्रत्व उनको लगता है परंतु ग्रह अपनी कक्षा में जा रहा है सुबह 3 बजे स्वाध्याय में संलग्न है ऐसा ग्रह जानता है तो उसे अपने मार्ग पर चलते रहना चाहिए जैसे ग्रह अपने मार्ग पर चलते हैं देखने वाले अपनी अपनी दृष्टि अलग अलग उसमें रख सकते हैं अब देखिए ग्रह कैसे देख रहा है
हाँ, अयि भो मित्राणि, ध्यानेन पश्यन्तु। सम्पूर्ण भ्रमणः भ्रमणं यदा भवति, इतः आरभ्य इतः आरभ्य ग्रह इतः आरभ्य यदा पुनः एतद् भचक्रस्य भ्रमणं कृत्वा पुनः यदा आगच्छति, इतः आरभ्य ग्रहः पुनः अत्र यदा आगच्छति, तावदेव तस्य द्वादश राशीनां भोगः कृतः। तदैव द्वादश राशीनां मेष वृष मिथुन कर्क सिंह कन्या तुला वृश्चिक धनु मकर कुंभ मीन एतेषां द्वादश राशीनां भ्रमणं कृत्वा अत्र आगतः। तर्हि ध्यानेन पश्यन्तु, कतिवारम् एतस्य, यदि भौमः एषः ग्रहः भौम अस्माभिः स्वीक्रियते, यत्र पीतवर्णीय चित्रे तर्हि भौमस्य रक्तवर्तते, रक्तवर्णम् अत्र कुर्मः। अत्र भौमः स्वकक्षायां गच्छति, परन्तु भेदेन किं दृश्यते, तस्य वक्रत्वं दृश्यते। यतोहि अत्रापि भूमि अत्र अस्ति, ग्रहः नास्ति। एषा भूमि वर्तते, नीलवर्णीय कुर्मः, एषा भूमि वर्तते। तर्हि अत्र स्थानं बुधस्य वा शुक्रस्य, ऋतुवर्णे अस्ति, एतत् स्थानमस्ति बुधस्य। बुधः स्वकक्षायां भ्रमति, भूमि स्वकक्षायां भ्रमति, केन्द्रे सूर्यस्य स्थानं, सूर्ये परितः सर्वे ग्रहाः भ्रमन्ति इति अत्र उपस्थाप्यते। अत्र पश्यन्तु एकवारं, कतिवारं बुधस्य वक्रत्वम् अस्माभिः दृश्यते इति प्रश्नः। तस्य समाधानम् अस्मासु एव दातव्यं वर्तते। पुनः एकवारं पश्यतु, एकस्मिन् भगणे कतिवारं वक्रत्वं भवति भौमादि पंचताराग्रहाणाम्। एतस्य वीडियो इत्यस्य पुनः दर्शनं कारयामि। 1 मिनिटस्य एव, 1 निमेषस्य एव वर्तते। पुनः पश्यन्तु। कतिवारं वक्रत्वं भवति, कोऽपि वक्तुं शक्यते? 3 वारं। त्रिवारम् एतस्य बुधस्य वक्रत्वं भवति। प्रत्येकग्रहस्य त्रिवारमेव वक्रत्वं भवति। एकस्मिन् भगस्य पूर्तिः यदा भवति, मेषादारभ्य मीनान्तं यदि ग्रहस्य भ्रमणं भवति, तस्मिन् काले भचक्रस्य भ्रमणभोगकालाभ्यन्तरे त्रिवारं ग्रहस्य वक्रत्वं भवति। वस्तुतः वक्रत्वं न भवति। यदि भूमि उपरि अस्माभिः दृष्टिः कृता, अत्र पश्यन्तु, एतद् यद् वर्तते, एतद् सूत्रं वर्तते, अस्माकं दृष्टिसूत्रम्, अस्माकं दृष्टिसूत्रं वर्तते। अस्माकं दृष्टिसूत्रे बुधस्य स्थानमत्र, बुधः संचरति स्वकक्षायां। तर्हि भूमौ उपविश्य बुधं यदा पश्यामः, बुधग्रहं यदा पश्यामः, तदा अस्माभिः दृश्यते, अस्माकं दृष्टिसूत्रद्वारा
यद अनुभूयते बुधः वक्रत्वं याति, परन्तु बुधः स्वकक्षायां सामान्यतया गच्छति, तत्र बुधस्य वक्रत्वं न भवति, परन्तु भूमौ उपविश्य बुधस्य यदि दर्शनं क्रियते तेन अस्माभिः ज्ञायते बुधस्य वक्रत्वं भवति। अनेनैव पंचभौमादि पंचताराग्रहाणां तद्वतेव स्थितिः वर्तते। अतः तया स्थित्या एव ग्रहाणां वक्रत्वम् अस्माभिः अनुभूयमानमस्ति। एतत् चलचित्रं सुधीश महोदयः समूहे अपि प्रेषणीयं वर्तते। भवान् अपि प्रेषयति चेत् तदा यूनिट्वत् अस्माकं कार्यं प्रचलति इति सकारात्मक सन्देशः सर्वेषां सम्मुखे गच्छति। अतः भवान् एतस्य नाम उल्लेखं कृत्वा तर्हि वक्रत्व ग्रहाणां भौमादि पंचताराग्रहाणां वक्रत्वं वा रेक्टोग्रेट पोजिशन इन all भौमादि पंचताराग्रहाणाम्। अस्तु, एकवारं पुनः दृष्ट्वा अग्रे चलामः, पुनः एकवारं पश्यामः। अत्र अनेन चलचित्रेण ग्रहाणां वक्रत्वं कथं भवति इत्यस्य समाधानम् अस्माभिः प्राप्तं। ग्रहाणां वक्रत्वं वस्तुतः न भवति, ग्रहाणां वक्रत्वं दृश्यमानमस्ति। वक्रत्वं नास्ति, केवलं दृश्यते, वक्रत्वं दृश्यते। सागर महोदय अत्र आगच्छतु वामभागे। तर्हि ग्रहाणां वक्रत्वम् अस्माभिः दृश्यते, न तु ग्रहाणां वक्रत्वं भवति। केवल अस्माकं दृष्टिसूत्रे ग्रहा वक्रिणा भवन्ति, न तु ग्रहा वास्तविके ग्रहाणां वक्रत्वं न भवति। केवल अनुभूयमानमस्ति, ग्रहा वक्री न भवति। ग्रहा प्लैनेट्स भौमादि पंचताराग्रह, five star is not moving in retrograde position. अतः अत्र एते ज्ञानमपि आवश्यकं वर्तते। अतः एतावत् ज्ञानम् अस्माकं कृते उपकाराय अस्ति। एतस्य चलचित्रस्य कृते सुधीश महोदयानां प्रति कार्तक्यं विनिवेदयामि सर्वेषां पक्षतः, मम पक्षतश्च। अस्तु, अत्र यत्र अस्माभिः भौमादि पंचताराग्रहाणाम् अल्पमूर्ति अस्ति, अतः तेषां गतौ अपि विलक्षणता वक्रत्वं वा अति वक्री तेषां दृश्यमानमस्ति। अनेन शीघ्रोच्च मंदोच्चपातैः किं विलक्षणा स्थितिः भवति। यतोहि एतावत् पर्यन्तं तु अस्माभिः ग्रहस्य यद् स्थानं प्राप्तं तद् स्थानं वर्तते मध्यमस्थानं। मध्यमस्थानं यदा अस्माभिः ग्रहस्य प्राप्तं, तत्र मध्यमस्थाने ग्रहस्य मध्यमस्थितौ किं विशेष अस्ति। ग्रहाणां मध्यमा स्थितिः यत्र अस्माभिः प्राप्ता, मध्यमा स्थितिः यत्र ग्रहाणाम् अस्माभिः प्राप्ता, तत्र मध्यमा स्थितिः तु केवल यन्त्रवत्
प्रतिदिनम् एकमेव गति वर्तते। यथा सूर्यस्य 69 कला 8 विकला, 69 कला 59 कला 8 विकला इति गति वर्तते सूर्यस्य मध्यमा गति। मध्यमा गति केषां ग्रहाणां कियद् भवति तद् चित्रं मया प्रेषितं, समूहे प्रेषितं, तत्र द्रष्टव्यं वर्तते। तत्र समेषां ग्रहाणां मध्यमा गति लिखिता। तर्हि ग्रहाणां मध्यमा गति कियद् भवति सूर्यस्य चन्द्रस्य, तर्हि एकवारं पश्यन्तु। समूहे प्रेषयामि, प्रेषितं, तदपि पश्यतु एकवारं। तेनैव अत्र पश्यन्तु, अस्मिन् चित्रे पश्यन्तु। तर्हि सूर्यस्य मध्यमा गति कियद् वर्तते? 59 कला 8 विकला 10 प्रतिविकला। चन्द्रस्य 13 अंशाः 10 कलाः 55 विकलाः प्रतिविकलाः 0। एवमेव अन्येषां ग्रहाणामपि तद् द्रष्टव्यम्। अग्रे अग्रे भवति एतस्य उपस्थापनं करिष्यामि। अत्र ग्रहाणां स्पष्टा गति, ग्रहाणां स्पष्टा गति ज्ञानाय उपक्रमः कः भवति तद्विषये चर्चा यदा क्रियते ततः प्राक् गति कतिधा गति भवन्ति। ग्रहाणां स्वस्वकक्षायां भ्रमणेन भूमौ उपविश्य किं वैशिष्ट्यं गतीनां वर्तते तद् वैशिष्ट्यम् अत्र उपस्थाप्यते। वक्रातिवक्रा विकला मन्दा मन्दतरा समा तथा शीघ्रतरा शीघ्रा ग्रहाणाम् अष्टधा गति। एता अष्टधा गति वर्तन्ते। तत्र अष्टधा गतिषु तर्हि कैटेगरी द्वयं क्रियते, प्रकारद्वयं। ऋज्विति गति भवन्ति। तत्रातिशीघ्रा शीघ्राख्या मन्दा मन्दतरा समा ऋज्वीति पंचधा गेया सा वक्रातिवक्रगाः। तर्हि द्वितीय कैटेगरी वर्तते वक्रातिवक्रा अनयोः कृते। तर्हि प्रथम कैटेगरी वर्तते ऋज्वीति संज्ञा। ऋज्वीति नाम शीघ्रा अतिशीघ्रा मन्दा मन्दतरा समा। एताः पंचगतयः भवन्ति ऋज्वीति गतयः। तर्हि एका गति अवशिष्टा, सा गति वर्तते कुटिला वा विकला। तर्हि विकला गतेः गणना ऋज्वीति गतौ अपि कर्तव्यं, वक्रत्व गतौ अपि कर्तव्यं। यतोहि अनप्रेडिक्टेबल वर्तते। कुत्रचित् शीघ्रतया वक्रत्वं, शीघ्रतया मार्गी, शीघ्रतया शीघ्रगति, शीघ्रतया मन्दगति। अतः तत्र बहु किमपि तत्र परिवर्तनं भवति। अतः तेन परिवर्तनेनैव तस्य कुटिला संज्ञा प्रदत्ता, तस्य विकला इति संज्ञा तत्र प्रदत्ता वर्तते। अग्रहा स्वस्वकक्षायां यथा यथा स्वस्य गति वर्तते तेन आधारेणैव ग्रहा स्वस्वकक्षायां चलन्ति। अत्र एतेषां स्पष्टीकरणाय तर्हि ज्यामानम् अस्माभिः ज्ञायते। ज्यामानस्य सूत्रं यद् हरिचन्दने उपस्थापितं, ज्यामान उत्क्रमज्यायाः तद् सूत्रम् उक्त्वा अग्रे चलामः। राशिलिप्ताष्टमो भागः प्रथमं ज्यातमुच्यते। अत्र ज्योतिषशास्त्रे ज्या शब्देन ज्यादस्य एव बोधः क्रियते। वस्तुतः ज्या, सिञ्जिनी, रज्जु, प्रत्यञ्जा एते पर्यायः शब्दाः। धनुषस्य या डोरी वर्तते, या रस्सी रोप वर्तते, तस्य एव नाम भवति गुण सिञ्जिनी ज्या। ज्या नाम साइन इन आंग्लभाषायाम् अपि तस्य नाम अस्ति। तर्हि ज्यार्थं
ज्यार्थम नाम तस्य अर्धमेव एकस्मिन् पादे यावत् मानम् अस्ति चापस्य लंबवत् मानम् अस्ति तस्य एव गणना अत्र ज्योतिषशास्त्रे अस्माभिः क्रियते। प्रथम द्वितीय तृतीय चतुर्थ पादे च पृथक् पृथक् प्रकारेण तस्य ज्यायाः मानम् अस्माभिः क्रियते पठ्यते च। अत्र राशिलिप्ताष्टमो भागः एकस्मिन् राशौ कलात्मकमानं भवति 18 शतानि कलात्मकमानं तस्य अष्टमांशः भवति 25+200 कलात्मकमानं तद् मानं भवति प्रथमज्यायाः यद् मानं वर्तते तद्वद् मानमेव तस्य चापस्य मानमपि तद्वत् तस्य ज्यायाः मानमपि तत् प्रथम चाप ज्या अनयोः अभेदः यतो हि वक्रत्वं न दृश्यते सरलरेखा एव प्रथमा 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 प्रथम चापः यः भवति स चापः ज्यावत् दृश्यते अर्थात ज्या चापवत् दृश्यते अर्थात अनयोः सरलत्वम् अनेनैव चाप ज्या अनयोः मानयोः अभेदः यथा चापस्य मानं भवति 25+200 कलात्मकं तावदेव मानम् अस्ति 25+200 कलात्मकमानं तावदेव भवति ज्यायाः मानम् एवमेव एवमेव द्वितीय चापस्य मानं कथं ज्ञातव्यं तद्विभक्तलब्धो न मिश्रितं तद्वितीयं तत्तद्विभक्त नाम 25+200 संख्यायां 25+200 इत्यस्य भागः दीयते चेत् तथा भागफल लब्धि रूपेण एक संख्या प्राप्यते एकस्य विशोधनं क्रियते ततः 25+200 इत्यस्मिन् एकस्य विशोधनं क्रियते चेत् तदा 24+200 कलात्मकमानम् आयाति प्रथम ज्यायाः यत् मानम् अस्ति तस्मिन् माने एतस्य योजनं क्रियते प्रथम ज्यायाः मानम् अस्माभिः यद् प्राप्तं तद् भवति 25+200 इत्यस्मिन् माने तर्हि 24+200 इत्यस्य योगः क्रियते तदा यद् मानम् अस्ति तद् मानं वर्तते 49+400 कलात्मकमानम् अस्ति द्वितीय ज्यायाः मानं प्रथम ज्यायाः मानमपि अस्माभिः ज्ञातं द्वितीय ज्यायाः मानमपि अस्माभिः ज्ञातं तदा एवमेव द्वितीय चापस्य मानं भवति 50 कलाधिक 400 ज्यायाः मानम् अस्ति एक विकलायाः ह्रासः दृश्यते अर्थात द्वितीय चापस्य यद् मानं वर्तते तत्र वक्रत्वं सामान्यतया दृश्यमानम् अस्ति केवल बहुप्रयासेन तस्य दर्शनम् अस्माभिः क्रियते अतः किं द्वितीय चापस्य मानं भवति 50 कलाधिक 400 तस्य ज्यामानम् अस्ति 49+400 कलात्मकमानम् अस्ति तस्य ज्यायाः एवमेव तृतीय चापस्य मानमपि अस्माभिः ज्ञायते तृतीय चापस्य नाम तस्य क्रमः भवति 25+200 क्रमशः योजनेन चापानां मानं तत्र भवति तृतीय चापस्य मानं भवति 75+600 तत्र मानं भवति तृतीय चापस्य परन्तु ज्यामानं किं भवति ज्यामानाय तर्हि 49+400 इत्यस्मिन् संख्यायाम् अत्र किं कृतं तस्यां संख्यायां तर्हि ततः एव विभागः दीयते तेन विभागेन भागफल रूपेण यद् प्राप्तं तस्य वियोगः पुनः तत्र कर्तव्यं तर्हि 449 इत्यस्मिन् 225 इत्यस्य भागः दीयते चेत् वा 224 इत्यस्य भागः दीयते चेत् लब्धि रूपेण द्वयं प्राप्तं तदा 224 इत्यस्मिन् द्वि अंकस्य विशोधनं क्रियते तदा 222 प्राप्यते अर्थात 22+200 अत्र प्राप्यते
तदा द्वितीय ज्यार्थं मानं यत् प्राप्तं, द्वितीय ज्यार्थं मानं प्राप्तं 49 अधिक 400 449 मध्ये 222 योजनीयं। तदा यदमानं भवति तद्मानं भवति तृतीय ज्यार्थमानं। तृतीय ज्यार्थमानं भवति 671। तर्हि चापमानं साइन, तर्हि तस्य कोण एंगल वर्तते 675। तस्य एंगल मध्ये ज्यामानं भवति, ज्यामानं तत्र भवति मानं वर्तते 671, अर्थात चतुर्कलायाः ह्रासः। एवमेव अन्येषां ज्यादपिण्डानां मानमपि अस्माभिः ज्ञायते। 24 ज्यापिण्डानां किं भवति तद् अस्माभिः श्रुतम्। एकवारं चित्रेण पश्यतु, मया प्रेषितं वस्तुतः, परन्तु एकवारं यदि दर्शनं भवति चेत् तदा तस्य प्रयोगः कथं भवेत् तद् विषये सम्यक् ज्ञानं भवति। अस्तु, पश्यन्तु एकवारम्। अत्र पश्यन्तु, अस्मिन् चित्रे 345 इति चापः, तर्हि एतस्य कलात्मकमानं क्रियते। 3 इत्यस्मिन् षष्ठी संख्याभिः संगुण्य 45 योजनेन संख्या भवति 25+200। अत्र 25+200 अत्र भवति इति चापस्य मानं। तर्हि अत्र ज्यार्थं मानम् एतद् भवति। अतः 225 इत्यस्मिन् चापे 225 ज्यार्थं प्राप्यते। तर्हि द्वितीये स्थाने 450 अत्र मानमस्ति चापस्य, अत्र मानमस्ति ज्यायाः। अतः ध्यानेन पश्यन्तु एकवारं। यत्र प्रथम चापमानं वदामि, अनन्तर ज्यामानं। तर्हि 225 प्रथम चापस्य ज्यायाः तद्वदेव। द्वितीय चापस्य मानं 440, तस्य एक कलायाः ह्रासः 449 वर्तते कलात्मकमानम्। एवमेव 675 तृतीय चापस्य, तस्य ज्यामानं भवति 671। एवमेव प्रकारेण ज्यामानानि अत्र 24 ज्यापिण्डानाम् अत्र उपस्थापितानि। एवमेव प्रकारेण उत्कर्मज्यायाः मानमपि अस्माभिः प्राप्यते। उत्कर्मज्यायाः मानं कथं भवति? तदा तस्य कृते सूत्रं दीयते। ज्योत्कर्मेण व्यासार्धात् उत्कर्मज्यादपिण्डका। तर्हि व्यासार्ध नाम त्रिज्या, अर्धव्यास, व्यासार्ध, त्रिज्या, एते समानार्थक शब्दाः। रेडियस इन आंग्ल भाषायां तस्य कृते शब्दः प्रयुज्यते, रेडियस। तर्हि ज्यामानं किं? तर्हि त्रिज्यायाः मानं किमस्ति? त्रिज्यायाः मानम् अस्ति 3438। अष्टत्रिंशताधिक शतं कला अधिकं मानम् अस्ति। तर्हि त्रिज्यायाः रेडियस कृते कलात्मक मानम् एतावत् अस्ति 3438 कला, एतावत् मानम् अस्ति। तर्हि व्यासार्धस्य त्रिज्यायाः मानं। ततः 23 ज्या मानं यदस्ति, 23 ज्या मानं यदस्ति तस्य विशोधनं क्रियते। तर्हि 23 ज्यायाः मानम् अस्ति 1,33,430 कलाधिकं 3431 इति 23 नंबर ऑफ ज्यामानं यद् वर्तते तद् एतावत् वर्तते। तर्हि तस्य मानस्य विशोधनं व्यासार्ध मानं 3438 इत्यस्मिन् विशोधनं क्रियते। तदा सप्तकला उत्कर्मज्यायाः प्रथम उत्कर्मज्यायाः मानम्। एवमेव द्वितीय उत्कर्मज्यायाः ज्ञानाय अपि स एव क्रमः अनुपालनीयः। व्यासार्धमानात् 22 नंबर ऑफ ज्यामानं तद् विशोधनीयं। 3438 माइनस 22 नंबर ऑफ ज्यामानं 3409 तस्य विशोधनं क्रियते चेत् तथा 29 नाम रन्ध्रयमला इति शब्दः भवति।
अत्र एकोनत्रिंशत् उत्कर्मज्यामानम् अत्र भवति उत्कर्मज्यायाः। अनेनैव प्रकारेण उत्कर्मज्यायाः मानानि अपि अस्माभिः ज्ञातानि वर्तते। तस्य अपि समाधानम् एकवारं तस्य मानानि कानि तद्विषयम् अपि अत्र पश्यन्तु। अत्र चित्रद्वारा एतस्य उपस्थापनं भवति। अत्र पश्यन्तु। अत्र कर्मज्यायाः उत्कर्मज्यायाः अनयोः अपक्रमः कथं दृश्यते। प्रथम उत्कर्मज्यायाः मानम् अस्ति 7, द्वितीये 29, एवमेव 66, एवमेव क्रमेण अस्ति। अत्र अपक्रमज्यायाः मानम् अत्र 71। अपक्रम नाम ह्रासः कियत् भवति तस्य त्रयोदश, अग्रे त्रयोदश, एवमेव क्रमेण एतस्य ज्ञानम् अस्ति। अतः 24 ज्यापिण्डानां मानम् अत्र उत्कर्मज्यापिण्डानां मानम् अत्र उपस्थापितम्। एतावत् पर्यन्तम् अस्माभिः कर्मज्यायाः उत्कर्मज्यायाः मानम् अस्माभिः प्राप्तम्। अधुना अद्य परमापकर्मज्यायाः मानं कथं भवति तद्विषये चर्चा क्रियते। परमापकर्मज्या नाम अपक्रम नाम क्रांति, अपक्रम नाम क्रांति, अपक्रम नाम क्रांति। परम अपक्रम परमापकर्मज्या इत्युक्ते परम क्रांति, सूर्यस्य परम क्रांति, सूर्यस्य दिनरात्रेश्च ह्रासः। प्रत्येकस्मिन् दिने 6 वादने सूर्योदयं, 6 वादने सूर्यास्तं न भवति। तत्र कारणं किम्? तत्र कारणं वर्तते भूभ्रमणं वा सूर्यस्य भ्रमणम्। अनयोः भ्रमणद्वारा एव दिनरात्रेश्च ह्रासः वृद्धिश्च भवति। कथम्? अत्र पश्यन्तु। भूमेः त्रिधा गतिः क्रियते। अत्र अस्मिन् वृत्तं दृश्यते न वा? वृत्तं दृश्यते। अस्मिन् वृत्ते भूमेः भ्रमणं भवति। अत्र भूमेः भूभ्रमणम् अत्र स्वीकुर्मः। वस्तुतः वृहदाकारः वर्तते, ये छल्ला निकाल दो। अत्र भूस्थानं वर्तते। भूमेः सिक्का नहीं गया, कोई नहीं, रहने दो। अत्र पश्यन्तु। अत्र एतस्मिन् ग्रहस्य भ्रमणं भवति। स्वस्वकक्षायां ग्रहस्य भ्रमणं भवति। तर्हि एतत्तु भचक्रभ्रमणं भवति। भचक्रभ्रमणं परितः भ्रमणं, मध्ये केन्द्रे सूर्यस्य स्थानं। तर्हि अत्र स्वकक्षायां भूमेः स्थानं। भूमि स्वकक्षायां भ्रम्यमाणम् अस्ति सूर्यपरितः भूमेः भ्रमणम् अस्ति। तर्हि प्रथम भ्रमणम् अस्ति भूमिः सूर्यं परितः भ्रमति। यदि भूकेन्द्रे की कक्षा यदि स्वीकुर्मः तदा केन्द्रे भूमि जियोसेंट्रिक यदि प्लैनेटरी पोजिशन यदि स्वीकुर्मः तदा केन्द्रे भूमि, अत्र सूर्यकक्षा, क्रांतिवृत्ते सूर्यस्य भ्रमणं भवति स्वस्वकक्षायाम्। एवं स्वस्वकक्षायां सूर्यस्य भ्रमणमस्ति भूमिं परितः। तर्हि इति तु प्रथम भ्रमणं। तर्हि द्वितीयः, अत्र पश्यन्तु, कोयन् यद् वर्तते तस्य परितः भ्रमणमपि अस्ति। स्वाङ्गभ्रमणं तस्य नाम भवति। स्वाङ्गभ्रमणम्, अक्षभ्रमणम् अपि तस्य संज्ञा भवति। अक्षभ्रमणं कृत्वा तर्हि तस्य अक्षभ्रमणं कृत्वा सूर्यपरितः भूमेः भ्रमणं भवति इति द्वितीया गति। ध्यानेन पश्यन्तु। सासा डांस वर्तते। सासा डांस वर्तते। तत्र नायिका वर्तते, नायकः अपि वर्तते। नायिकायाः हस्तस्य अङ्गुलिं स्वीकृत्य
अङ्गुलीं स्वीकृत्य तर्हि सा तत्र नायकस्य परितः तस्य भ्रमणं अस्ति। नायकस्य परितः तस्य भ्रमणम् अस्ति। तर्हि इति इति भ्रमणमस्ति। परितः भ्रमणं भचक्रभ्रमणं द्वितीय। तर्हि सा यदा नायकपरितः यदा भ्रमति तस्मिन् काले सा स्वपरितः अपि भ्रमति। अर्थात एवं भ्रमणं कृत्वा सा नायक परितः भ्रमणं करोति। सा तस्य डान्सस्य नाम नृत्य विशेषः वर्तते सा इति। विवाह उत्सवः प्रायः कालः विवाह आमन्त्रणपत्राणि बहूनि प्रत्येकस्मिन् गृहे आगतानि एव समेषां पार्श्वे तत्र सा डान्स् कर्तव्यं। सा डान्स् नृत्येन किं ज्ञायते भूभ्रमणं भचक्रभ्रमणं कथमस्ति। भचक्रभ्रमणेन अपि तस्य द्वितीय भ्रमणं स्वाङ्गभ्रमणमपि तत्र कथं भवेत्। स्वपरितः नायिका भ्रमति एवमेवं तर्हि स्वपरितः भ्रमणं कृत्वा नायकस्य परितः अपि भ्रमणं करोति। द्विधा गति अत्र भूमेः अत्र अस्माभिः ज्ञातं। तर्हि त्रिधा तृतीय स्थिति का वर्तते। तृतीय स्थिति वर्तते तेन अत्र पश्यन्तु एकवारम्। एतस्य वृत्तस्य भागद्वयं कुर्मः। मध्ये उपरितः उपरिष्टात् स्थानात् रेखा क्रियते। अत्र रेखा कृतम् इति। यदा ग्रहस्य भ्रमणम् अत्र भवति स्वाङ् भ्रमणम् अस्ति। स्वाङ् भ्रमणं करोति अक्षस्य भ्रमणं करोति। अक्षस्य भ्रमणं कृत्वा सः सूर्यपरितः अपि तस्य भ्रमणम्। अत्र पश्यन्तु। अत्र उत्तरे भू इत्यस्य स्थानं। यदि भूमि उत्तरे अस्ति तदा सूर्यस्य स्थानं दक्षिणे। भूमि उत्तरे अस्ति भूस्थानम् उत्तरे तदा इत्यस्य अभिप्रायः अस्ति सूर्यः दक्षिणे अस्ति। एवमेव भूमेः दक्षिणे स्थितिः। यदि भूमेः दक्षिणे अस्ति तदा सूर्यः वामे। यदि भूमि दक्षिणे तदा सूर्यः दक्षिणे। यदा सूर्यः वामे तदा दक्षिणे भूमि। एवमेव अनेन किं भवति। अनेन भवति उत्तरगोले दक्षिणे गोले च सूर्यस्य सञ्चलनम्। अधुना एतद् सूर्यं स्वीकुर्मः। एषः सूर्यः अस्ति। सूर्यः कुत्र भ्रमति स्वकक्षायाम् इति क्रान्तिवृत्तम् अस्माभिः स्वीकृतं। क्रान्तिवृत्ते सूर्यस्य भ्रमणम् अस्ति। स्वाङ् भ्रमणमपि अस्ति। भूमेः परितः अपि भ्रमणम् अस्ति। अत्र सूर्यस्य स्थानम् उत्तरे इत्युक्ते भूमेः स्थानं दक्षिणे। सूर्य एवं उत्तरे सञ्चलनं कृत्वा दक्षिणदिशि यदा सूर्यस्य स्थितिः वर्तते दक्षिणस्थितिः यदा सूर्यस्य स्थितिः वर्तते तदा भूमेः स्थितिः उत्तरे। यदा सूर्यस्य स्थितिः उत्तरे तदा भूमेः विरुद्धदिशि। अधुना मेषराशितः आरभ्य कन्यान्तं यदा सूर्यः अस्ति सायं सूर्यः मेषादितः कन्यान्तं यदा भवति तदा उत्तरगोलः उत्तराक्रान्ति तस्य भवति। उत्तराक्रान्ति तस्य संज्ञा। यदा सायं सूर्यः तुलादितः मीनान्तं यदि सायं सूर्यः अस्ति तदा दक्षिणाक्रान्ति अर्थात दक्षिणगोलः गोलार्थः वा। अधुना सूर्य तुलाराशौ प्रविश्यमानम् अस्ति। सायं सूर्यः कदाचित् वृश्चिक राशौ तस्य स्थितिः वर्तते। यतोहि अद्य कदाचित् कति अंशाः कस्मिन् अंशे सूर्यः अस्ति प्रायः 20 अंशानां पार्श्वे एव इति मन्ये।
तुला राशौ 20 अंशाः सूर्येण पूरिताः। तदा यदि 25 अयनांशं मत्वा यदि तत्र योजयामः, 25 20 प्लस 25 देन 45 अंशाः भवन्ति, इत्युक्ते वृश्चिक राशौ 15 अंशेषु सूर्यस्य स्थितिः। तदा तुलादितः मीनान्तं दक्षिणगोले सूर्यस्य स्थितिः, अर्थात अत्र दक्षिणगोले सूर्य अस्ति। दक्षिणगोले अस्ति सूर्य, अनेनैव उत्तरे उत्तरे भारत तु विश्वस्य उत्तरभागे भारतस्य स्थितिः। अत्र संपूर्ण भारतात् दक्षिणे सूर्ये गतः, अर्थात दक्षिणे ये प्रदेशाः वर्तन्ते, ये देशाः दक्षिणे वर्तन्ते, तेषां पार्श्वे सूर्यस्य गमनं जातं। तेन किं भवति, अस्माकं स्थानात् दूरे, अर्थात दक्षिणे गोले अस्ति सूर्यः। तेन किम् अस्ति, तेन ऋतूनां ज्ञानम् अस्माभिः क्रियते। अत्र शरद ऋतु प्रचलति। शरद ऋतु किमर्थं, यतोहि सूर्यस्य डिस्टेंस बिटवीन वी एंड सन, बोथ अर्थ एंड सन, बोथ differences is north in earth and south in sun position. तर्हि सूर्यः दक्षिणदिशि गच्छति, दक्षिणगोले गच्छति। किमर्थं दक्षिणगोले? तुलाराशितः अधिकं मानमस्ति। परं दक्षिणे कदा गच्छति सूर्यः? परं दक्षिणे दिसम्बर मासस्य 22 दिनाङ्के, दिसम्बर मासस्य 22 दिनाङ्के सूर्यस्य परं दक्षिणे स्थितिः। तुलादि कदा भवति? 23 सितंबर। अरे 23 सितंबर से भैया दिन जो है वो सूर्य का स्थिति दक्षिण में जाने लगेगा। सूर्य यदा सूर्य दक्षिणे गच्छति तदा किम् अस्ति? तदा सूर्योदयमाने ह्रासः, सूर्योदयमाने अर्थात सूर्योदयमानं सपाद 7 कदाचित् सपाद 6 कदाचित् 6:30 सूर्योदयः। यदि सूर्योदय 6:30 अस्ति, तदा सूर्यास्तकालः 12 हावर्स माइनस सनराइज टाइम, देन सनसेट टाइम। 12 हावर्स माइनस सनसेट टाइम, then bhavati sunrise time. Sunrise and sunset both time equal is 12 hours.